आम्, आरब्धवान्। नमस्ते। नमस्ते। अ, अधुना शनिवासरः, कार्तिकशुक्लपक्षतृतीया, पञ्चपञ्चाशत् प्रसङ्गः। हुँ, सम्यक् अस्ति खलु? आम्। ओके। सो अधुना वयं संस्कृत क्रॉसवर्ड क्रीडामः। सो अहं मम स्क्रीन् शेर् करोमि। हुँ, हुँ। और प्रथमतः काव्या भगिनी भवती वदतु, बिकास् यतः क्रॉसवर्ड थिङ्किङ्ग् इस् रिक्वैर्ड्, सो इट् विल् टेक् टैम्। ओह! काव्या महोदय, भवती प्रथमं गन्तुम् इच्छति वा? आम्, अस्तु अस्तु। अस्तु। ओके। कृपया अ आम्, अस्तु। मुखं दर्शयतु। मास्तु। भवती जानाति खलु अहं कथमस्मि। न, न, वयं विस्मृतवन्तः। चिन्ता मास्तु, चिन्ता मास्तु, वयं मिलामः पुनरेकवारम्। अस्तु। वयमद्य गुलिगादैवस्य विषये किञ्चित् जानीमः। गुलिगः अपि शिवस्य गणः। सः अपि तुळुनाडोः एकः क्षेत्रपालकः एव। तस्य प्रकृतिः बहु राजसिकी। पञ्जुर्ल्याः प्रकृतिः तत्समाने नास्ति। सः किञ्चित् राजसिकी, किन्तु गुलिगः बहु राजसिकी अस्ति। तस्य शक्तिः अति उग्रः। तस्य कथाम् इदानीं वयं शृण्मः। एकस्मिन् समये कैलासपर्वते शिवः उग्रं तपः अकरोत्। तस्य तपश्शक्तिः अप्रमेया आसीत्। देवाः अपि भयभीता आसन्। तस्मिन् समये तस्य ललाटात् एकः स्वेदबिन्दुः अपतत्। तस्मात् बिन्दोः एकः शक्तिः उत्पन्ना। सः शक्तिः अतीव घोरा। सः ज्वालाम् अपि ज्वालयितुं समर्थः। सः एव गुलिगः। तस्य गर्जनं त्रिलोकं कम्पितवान्। भयभीतः देवाः शिवस्य समीपं गतवन्तः। शिवः उक्तवान्, एषः मम तनयः, एषः मम गणः भूत्वा लोकं पालयतु, धर्मं रक्षयतु इति। दिनानि गत्वा गुलिगः बहु अहङ्कारेण पूरितः अभवत्। सः चिन्तितवान्, अहं शिवस्य सृष्टिः, अतः अहमेव शिवः इति। सः ऋषीन् पीडयितुं प्रारब्धवान्। तस्य क्रोधः अपि असंयतः आसीत्। अतः शिवः, त्वं भूलोकनिवासी भव, तत्र जनान् पालय, त्वं कदापि मोक्षं न प्राप्स्यसि इति शापं दत्तवान्। ततः परं गुलिगः क्षेत्रपालकस्थानं स्वीकृत्य तुळुनाडोः जनपालनं धर्मरक्षणं च करोति। सः पात्रधार्यरूपेण पञ्जुर्लिसमाने एव धर्मवचनं दत्वा न्यायाधीशः भूत्वा तिष्ठति। तावत्। धन्योऽस्मि काव्या महोदय। सम्यक् अस्ति। ओके। वयं किञ्चित् समयं वेट् कुर्मः। न, न, आरम्भं करोतु महोदय। अहं न जानामि महीन्दन् महोदय आगच्छामि वा, आगच्छति वा अथवा न इति। ओके। ओके, अहं मम स्क्रीन् शेर् करोमि। दृश्यते वा? आम्। ओके। एतत् सुलभः अस्ति। एषः क्रॉसवर्ड सुलभः अस्ति। ओके, फर्स्ट वन I have solved. ओके, सो वर्ड्स, पदानि, शब्दानि आङ्ग्लभाषायां सन्ति. हुँ, Like for example, उदाहरणं, main character in Ramayana won across RAMA Rama. Okay, so first one I have solved. So you can start solving. Discuss कुर्मः, क्रीडामः. हुँ। So ओह! would you like? अर्थात् अक्षराणि आङ्ग्लभाषायां सन्ति वा? Yeah. ओह! अस्तु, अस्तु। हुँ, ओके, डौन्।
आरम्भं Invitation. कुर्मः। हा केवलम् अक्षराणि आङ्ग्लभाषायां किन्तु पदानि संस्कृतेन संस्कृतं खलु संस्कृतमेव नमस्ते महोदय। नमो नमः। नमो नमः। अद्य वयम् आङ्ग्लभाषा संस्कृतस्य मिश्रणं कृत्वा क्रीडा क्रीडामः। अति उत्तमं। सुलभं। सुलभम्। ओ, अ, अ, कथं करणीयं नमिता महोदय? एकमेकं कृत्वा प्रयासं करणीयं वा अथवा कथं? न सर्वे कुर्वन्तु at the same time, like whoever gets the answer, you can keep on telling. टु किल् हननं हत्य, बट् परन्तु हत्य त्रयः स्थानाः एव सन्ति खलु? अहं हिंट ददामि। टु किल धातु अस्ति। ओ ओ धातु वा? ओ हत् न? धातु किं काव्यमध्ये भवती जानाति वा? हन् धातु वा हन् अहमपि न हन् जानामि हा हन् Yeah, हन्। HAN Yeah, yeah. Okay, अहं लिखामि। हन्। Okay. Next. टु सिङ्ग् सर्वाणि धातुपदानि एव वा अथवा? Wherever I have written to sing, like to kill, that is dhatu. ओ ओ अस्तु। टु सिङ्ग् टु सिङ्ग् 6 गास् वा 6 down. गास् यथा काव्यमहोदय उक्तवती। न धातु गास् नास्ति। गायति धातु। गाय् गाय हा गाय गी No, गी अपि अस्ति खलु? गी न GEE गी। न नास्ति। अहं धातुरुपुस्तकं समीपे स्थापयामि। No cheating. अहं वीडियो ऑफ कृत्वा अहं वीडियो ऑफ कृत्वा करोमि। No Google also. 10th दशम अस्ति अक्रॉस अस्ति नो द्वौ एव। Yeah, 10 across. अस् टु Us, एक्सिस्ट yes, अस् that's अस् धातु। yes, us धातु। अर्थात् दशम दक्षिणायन खलु? हाँ सम्यक्। worship. दशम to worship, again धातु। अर्चन Ear close. धातु अस्ति। अर्च धातु वा? Yeah. अर्च। काव्य भगिनी महीन्दर महोदयः। काव्य महोदय किमर्थं न उक्तवती खलु? सा सर्वं जानाति। यदि सा वक्तुम् आरम्भं करोति चेत् टक् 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 क्रीडा समाप्तम्। हाँ महीन्दर महोदय वद् धातु वा Which one? 11th down To speak. Here 11 down. कथम् उक्तवती? किम् उक्तवती? वद् VAD वद् Okay, but actually वक् वाक् वच् वक् no. So there is one more उक्त no. नास्ति वा? No. वाक् न वा? VAK वदति धातु किम्? वद् धातु अहं न जानामि। अहम् अन्य शब्दं जानामि। अन्य धातु for speak. ओ
Okay, you can try some other. You can try across. ब्रू परन्तु Ah, वद् किमर्थं सम्यक् नास्ति? वद् अपि अत्र आगच्छति खलु? yes. What dhatu asti, then it is correct. I think वद् minder अस्ति, हा। ब्रू brew, yeah, brew. ओ, ब्रूयात्, ब्रू। Hmm. कथ इति एकम् अस्ति। कथा, कथयति, Am. ब्रू। Okay, you can try across now. अक्रास् इत्युक्ते किं संस्कृते? East. पूर्व पूर्वदिशायां. दक्षिणायन, पूर्वायण। आम्. अस् As over, Mahodaya, as over. See, I have written 10 अस् across. अभवत्। As abhavat. ओके परन्तु सा किञ्चित् उपरि अस्ति, अतः मार्गः वा फोर्त् वा आम् 4 across margam asti. मार्गम् ब्रू धातुरूप अहं न उपयोगं कृतवान्, परन्तु अहं सङ्कल्पं स्वीकरोमि। अहं ब्रवीति, Fifth down. ब्रूतः, ब्रुवन्ति, एतत् सर्वम् अहम् अपि पठामि। फिफ्थ डाउन इज आरंभम So it is 5th down is began. So past tense asti. आरब्धम Bhutakala. आरब्धम। Yeah. Arabdha. आरब्ध। काव्या भगिनी एक्सपर्ट अस्ति. आम्। नास्ति 7 down forest बहु सुलभम अस्ति. अरण्य वा? Yeah. Correct. अरण्य। Aranyam I have written. महिन्तन भवता नाम महिन्तन अथवा महेन्द्रन? महिन्दन् न, तमिळ् भाषायां किञ्चित् महेन्द्र मिश्रणशब्दाः न सन्ति। ओके भवान् ट्राई करोतु. महेन्द्रन् एव महिन्दन् इति। which one now Okay. 3 having descended. 3 down. 3a can descended 2 डाउन आरोहण अवरोहण नास्ते. बहु सन्तोषेण नमिता अहं जानामि सर्वे एतत् वदिष्यन्ति इति, परन्तु अहं न अहमेव रचितवती खलु. 2 डाउन आमन्त्रं वा न invitation. अवतर 3 down is it? No. आह्वानं वा करेक्ट. आह्वानं. महीन्दन् महोदय, भवान् भवतः मित्रं अस्ति खलु, निखिल, तस्य आह्वानं करोतु कृपया। किमर्थं न आगच्छति? बहुकालं I didn't talk with him for a long time, only sending reels in Instagram. आह्वानं करोतु, अग्रिमशनिवासरे आगच्छतु इति। आह्वयामि। तृतीय दक्षिणायन अहं न जानामि। यदि
उत्तीर्य परन्तु अ अस्ति हा हा भवान् क्लोज अस्ति अवतीर्य वा यस यस ओ सम्यक् सर्वे सर्वं जानन्ति हम्म, ओके आ, नेक्स्ट 6 across gana. oh you are too good हम्म, 6 कथं down gas नास्ति वा गाय gas गायति धातु गाय gas कोऽपि नास्ति वा गी गा no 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 okay we can try 9 सङ्केतः ददातु महोदय huh very close like तत् सङ्केतः नास्ति second letter I will tell second letter aham हा vadami अस्तु GA very helpful gas dhatu no. I mean I hope I'm right you know 9 down hint किम् अस्ति ha 9 down Shiva Shiva. रुद्र रुद्र न no ईशा वा no बब्रु न केवलं द्वे शब्दानि द्वे शब्दे अवशिष्टः आम् ओके अहं हिंट ददामि हा हेच् हरा हरा हरो हरा okay this one letter I hope I'm right because you people are saying all kinds of words for gayati dhatu अहम् इदानीं प्रति अक्षराणि वदामि गै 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 yes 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 GI अहं चीटिंग कृतवान् क्षम्यताम् सम्यक् सम्यक् न न अहं चीटिंग कृतवान् ओ अहं वञ्चनं कृतवान् भवत्याः वञ्चनं कृतवान् भवान् गूगल कृतवान् आम् आम् points cut negative नेगेटिव शून्य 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 okay okay so agre gacchama so one surprise game asti ओ एतत् सरप्राइज नास्ति वा न न न I had already mentioned अहं पूर्वमेव उक्तवती crossword क्रीडामः now I will share my screen and show another game okay so varnasya nama vadatu shabdam na okay so one example काग्निटिव् गेम् अस्ति अस्माकं किं रिसर्च् सर्व मध्ये एतत् वयं कुर्मः किं रिसर्च् अहं न अवगतवती काग्निटिव् रिसर्च् मध्ये एतत् ओ सर्वं आम् एतत् आङ्ग्लभाषायाम् अस्ति अहं संस्कृतमेव लिखितवती so for example you are saying the word pita but you have to tell the name of the color that is neela okay who is going to go first महीन्दन् महोदय सः लाइक बहु दूरं अस्ति खलु
बेङ्गलूरुनगरे हाँ, नास्ति, अतः सः इस् लैक् गेस्ट्। आम् वैद्यन् महोदय। Now I have to tell about the without telling the Neela, I have to explain the color, is it? You have to lead. No, you have to tell the name of the color, that is Neela, Rakta, like that for all the Patala. words you yeah. Okay, it's already written. I न didn't न get न it. न न यत् लिखितमस्ति तद् न, यस्मिन् वर्णे लिखितमस्ति अस्तु तद् अस्तु वक्तव्यम्। नीलवाक्यं रक्तवर्णे अस्ति। Now you have to tell the name of the color and continue. Tell the name of all the यथा colors. भवान् उक्तवान् खलु नील शब्दः रक्तवर्णे, परन्तु नील अस्ति इति न वक्तव्यं, केवल नील रक्त पाटल कृष्ण एतादृश। अस्तु अस्तु रक्त। Tell for all the words that you see on the screen. Okay, नील रक्त पाटल like Krishna. Orange is what? Naranga. Naranga. Neela. Fast. Neela. Pita. Patala. Pita. Naranga. Krishna. Harita. Krishna. Rakta. Neela. Naranga. Patala. Pita. Harita. Wow. बहु सम्यक्। ओके, अधुना इदानीम् अहम् अरेञ्ज्मेण्ट् चेञ्ज् करोमि। ओके, क्रमः अन्यक्रमः अस्ति अत्र। अस्तु, हरित नील एतत् किम्? Okay. No, not no mistake. Wait. I'm getting confused. Yeah, mistake नास्ति. Yeah. स्वर्ण इति वक्तव्यं वा किं वक्तव्यम् अत्र? This is पीत. अस्तु, पीत एव अहं वदामि। हरित नील पीत रक्त नील पाटल नारंग कृष्ण नील रक्त पाटल पीत कृष्ण हरित पीत हरित रक्त पाटल नील। ओके, सम्यक्, बहु सम्यक्। ओके, काव्या भगिनी प्रथम पैराग्राफ। नील रक्त पाटल कृष्ण नारंग नील पीत पाटल नारंग वा? wrong. नारंग न, कृष्ण। Second line मध्ये Krishna is written in orange, no? पुनः वदतु। Oh, okay. I'm seeing the first line still. Okay. Sorry. अस्तु। नील रक्त पाटल कृष्ण नारंग नील पीत पाटल पीत नारंग कृष्ण हरित कृष्ण रक्त नील नारंग पाटल किमस्ति? पीत हरित। ओके, मम समीपे प्राइज नास्ति, पारितोषिकम्। अस्तु, धन्योस्मि नमिता महोदय। थैंक यू, धन्यवादः। अस्तु, अत्रैव स्थापयामः वा? If anybody has anything else to say, because I thought it will take a lot of time. No. Everybody is very smart. वयं बुद्धिमन्तः सन्ति। No, not सन्ति, स्मः, बुद्धिमन्तः स्मः। महिदन् महोदय, भवान् किञ्चित् वक्तुम् इच्छति वा? बहु
स्थाने भवान् अपि गतवान् खलु? Yeah, but I didn't prepare anything. अस्तु, अग्रिमशनिवासरे कुर्मः। अस्तु अस्तु, अत्रैव स्थापयामः। अग्रिमशनिवासरे पुनर्मिलामः। पुनर्मिलामः एतत् मम सर्वेभ्यः पिता। पुनर्मिलामः। धन्यवादः। शुभरात्रि। शुभरात्रि। शुभरात्रिः।